ॐ नमः शिवाय श्रीमदात्मने गुणैकसिन्धवे नमः शिवाय दामलेशदूतकोकबन्धवे नमः शिवाय नामशेषितानमत्मबान्धवे शिवाय पामरेतर सर्वेतविप्रबालपालते नमः शिवाय शूलभिन्न दुस्तदक्षफालते नमः शिवाय मूलकारणाय कालकालते नमः शिवाय पालयाधु इष्टवस्तु मुख्यदानहेतवे नमः शिवाय दुष्टदैत्यवंशधूमकेतवे नमः शिवाय सृष्टिरक्षणाय धर्मसेतवे नमः शिवाय अष्टमूर्तये वृषेन्द्रकेतवे नमः शिवाय आपरद्रिबेटङ्कहस्तते नमः शिवाय पापहरि दिव्यसिन्धुमस्तते नमः शिवाय पापहरिणीलसन्नमस्तते नमः शिवाय शापदोषकण्डनप्रशस्तते नमः शिवाय व्योमके सदिव्यभव्यरूपते नमः शिवाय हेममेदिनिधरेन्द्रचापते नमः शिवाय नाममात्रदग्धसर्वपापते नमः शिवाय कामनैकतानहृत्तुरापते नमः शिवाय ब्रह्ममस्तकावली पद्धते नमः शिवाय जिह्मगेन्द्रकुण्डलप्रसिद्धते नमः शिवाय ब्रह्मणे प्रणीतवेदपद्धते नमः शिवाय जिह्मकालदेहदत्तपद्धते नमः शिवाय कामनाशनाय शुद्धकर्मणे नमः शिवाय यमान शर्मणि नमः शिवाय हेमकान्ति चाकचक्यवर्मणि नमः शिवाय सामजासुरङ्गलप्तशर्मणि नमः शिवाय जन्म मृत्युघोरदुःखहरिणी नमः शिवाय चिन्मयैकरूपदेहदारिणे नमः शिवाय मन्मनोरधावपूर्तिकारिणे नमः शिवाय सन्मनोगताय कामवैरिणे नमः शिवाय यक्षराजबन्धवे दयाळवे नमः शिवाय दक्षपाणिशोभिकाश्चिनालवे नमः शिवाय पक्षिराजवाहृच्छयालवे नमः शिवाय अक्षिफालवेदपूततालवे नमः शिवाय दक्षहस्तनिष्ठजातवेदसे नमः शिवाय ह्यक्षरात्मने समत्विडौजसे नमः शिवाय दीक्षिताप्रकाशितात्मतेजसे नमः शिवाय उक्षराजवाहते सतां गते नमः शिवाय राजसाचलेन्द्रसानुवासिने नमः शिवाय राजमाननित्यमन्दहसिने नमः शिवाय राजकोरकावतं सभासिने नमः शिवाय राजराजमित्रताप्रकाशिने नमः शिवाय दीनमानबालिकामदेनवे नमः शिवाय सोनवानदाहकृत्कृशानवे नमः शिवाय ण्डभानवे नमः शिवाय सर्वमङ्गलाकुचाक्रशायिने नमः शिवाय सर्वदेवतागणातिशायिने नमः शिवाय पूर्वदेवनाससंविधायिने नमः शिवाय सर्वमन्मनोजभङ्गदायिने नमः शिवाय तोकभक्तितोऽपि भक्तपोषिणे नमः शिवाय मा करन्दसारवर्षिभाषिणे नमः शिवाय एकबिल्वदानतोऽपि तोषिणे नमः शिवाय नैक नमः शिवाय सर्वजीवरक्षणैकशीलिनी नमः शिवाय पार्वतीप्रियाय भक्तपालिने नमः शिवाय दुर्विदक्तदैत्यसैन्यदारिणी नमः शिवाय सर्विणैकपालिने नमः शिवाय पाहि मामु मानोज्ञदेहते नमः शिवाय देहिमेव रंसितादृगेहते नमः शिवाय समूहते नमः शिवाय स्नेहितप्रसन्नकामदोहते नमः शिवाय मङ्गलप्रदाय गोतुरङ्गते नमः शिवाय गङ्गायतरज्जितोत्तमाङ्गते नमः शिवाय सङ्गरप्रवृत्तवैरिभङ्गते नमः शिवाय अङ्गजारये करे कुरङ्गते नमः शिवाय इति दक्षणप्रदानहेतवे नमः शिवाय आहिताग्निपालकोक्षकीतवे नमः शिवाय देहकान्तिदूतरौप्यदातवी नमः शिवाय गेहदुःखपुण्यधूमकीतवे नमः त्रक्षदीनसत्कृपाकटाक्षती नमः शिवाय दक्षसप्तन्तुनाशदक्षती नमः शिवाय वृक्षराजभानुपावकाक्षती नमः शिवाय रक्ष मां प्रसन्नमात्ररक्षती नमः शिवाय नक्कुपाण्डये शिवाङ्कराय ते नमः शिवाय सङ्कटाब्धितिर्न किङ्कराय ते नमः शिवाय पङ्कभीषिताभयङ्कराय ते नमः शिवाय पङ्कजाननाय शङ्कराय ते नमः शिवाय कर्मपासनासनीलकण्टती नमः शिवाय शर्मदाय नर्यभस्मकण्डती नमः शिवाय निर्ममर्षि सेवितोपकण्टती नमः शिवाय कुर्महीनतीर्नमत्विकुण्डती नमः शिवाय विष्टपादिपाय नम्रविष्णवी नमः शिवाय प्रवृत्ताचरिणवी नमः शिवाय इष्टवस्तु नित्यतुष्टजिष्णवी नमः शिवाय कष्टनाशनाय लोकजिष्णवी नमः शिवाय अप्रमेय दिव्यसुप्रभावते नमः शिवाय सत्प्रपन्नरक्षणस्वभावते नमः शिवाय स्वप्रकाशनिस्तुलानुभावते नमः शिवाय विप्रडिम्बदर्शितार्थ सेवकाय मे मृडप्रसीदते नमः शिवाय भावलभ्य नमः शिवाय तावकाक्षदेवपूज्यपादते नमः शिवाय तावकाङ्ग्रिभक्तदत्तमोदते नमः शिवाय भुक्तिमुक्तिदिव्यभोगदायिने नमः शिवाय शक्तिकल्पितप्रपक्तिभागिने नमः शिवाय नमः शिवाय युक्तसन्मनः सरोजयोगिने नमः शिवाय अन्तकान्तकाय पापहरिणे नमः शिवाय शन्तमाय दन्तिचर्मधारिणे नमः शिवाय सन्तता नमः शिवाय जन्तुजातनित्यसौख्यकारिणे नमः शिवाय शूलिने नमो नमः कपालिने नमः नमः शिवाय लीलिने विशेषरुण्डमालिने नमः शिवाय शीलिने नमः प्रपुण्यशालिने नमः शिवाय शिवपञ्चाक्षरमुद्राम् चतुष्पधोल्लासपत्यमणिमघटिताम् नक्षत्रमालिकामिह ददुपखण्डं नरो भयेत्सोमः इति श्रीमत्परमाहंस परिभ्राजकाचल्यस्य श्रीगोविन्दभगवत्पूज्य पादशिष्यस्य श्रीमशङ्करभगवतः कृतौ शिवपञ्चाक्षर नक्षत्रमाला स्तोत्रं सम्पूर्णं ना वीडियो कुक्के लैक् षेर् सब्स्क्रैब्दी